अजियं जी असव्वभयं सन्तिं च पसन्त सव्वगयपावं। जय गुरु सन्ति गुणकरे दोवी जिनवरे पणिवयामि गाहा। ववगय मंगुल भावे तेहं विउल तव निम्मल सहावे। निरुवम महप्प भावे थोसामि सुदिट्ठ सद्भावे गाहा। सव्व दुःखप्पसन्तीनं सव्व पावप्पसन्तीनं सया अजिय सन्तीनं नमो अजिय सन्तीनं सिलोगो। अजिय जिन सुहप्पवत्तणं तव पुरिसुत्तम नाम कीर्तणं तहय धीमयिप्पवत्तणं तवय जिनुत्तम सन्ति कीर्तणं मागहिया। कीरि आविहि संचि अकम्म किलेस विमुखयरम्। अजि अं नीचि अं च गुणेहिं महा मुनि सिद्धिगयम्। अजि असय सन्ति महामुनिनो विअसन्ति करम्। सययं मम निवुइकारण यं च नमं सणयम्। आलिङ्गणयम् पुरिसा जयि दुःखवारणं जय्य विमग्गः सुखकारणम्। अजियं सन्तिं च भावओ अभयकरे शरणं पवज्जहा मागहिया। अर ईर इति मीर वीर हि अमुवरय जर मरणम्। सुर असुर गरुल भूय गवई पयय पणिव इयम्। अजि अमहमवि असुनयनय निऊणमभयकरम्। शरणमुवसरि अभुविदि विजमहि अं सयय मुवणमे संगययम्। तं च जिनुत्तममुत्तमनित्तमसत्तधरम्। अज्जव मद्दव खन्ति विमुति समाहिनिहिम्। सन्ति करं पणमामिदमुत्तमतीर्थयरम्। सन्ति मुनि मम सन्ति समाहि वरं दिशउ सोवाणयम्। सावत्थि पूर्वपत्थिवं च वरहत्थि मत्थय पसत्थ वित्थिन्न सन्ति अं थिर सरिच्छवच्छं मयगललीलाय माणवर। गन्ध हत्थि पत्थाण पत्थियं सन्थ वारिहं हत्थि हत्थ बाहुं धन्त कणग रुवग निरुवहय पिञ्जरम्। पवर लक्षणो वचिय सोम चारुरुवं सुई सुह मणाभिराम परम रमणिज्जवर देवदुन्दुहि निनाय महुरयर सुहगिरं वेढ ओ। अजियं जी आरिगणं जिय सव्वभयं भवो हरि उं प्रणमामि अहं पयओ पावं पसमे उमे भयवं रासालुद्ध ओ। कुरु जणवय हत्थिना उर नरिसरो पढमं तो महाचक्रवर्ती भोए महप्पभावो। जो बावत्तरी पुरवर सहस्स वर नगर निगम जणवय वई बत्तीसा रायवर सहसाणु याय मग्गो। 14 वर रयण नव महानिहि 64 सहस्स पवर जुव इन सुंदर वई। चुलसी हयगय रहसय सहस्स सामी छन्न वई गामकोडी सामी आसी चोभार हम्मी भयवं वेढ ओ। तं सन्तिं सन्तिकरं सन्तीनं सव्वभया सन्तिं थुणामि चीनं सन्तिं विहेउ मे रासानन्दी अयम्। इखाग विदेह नरिसर नरवस हा मुनिवस हा नवसारयससि सकलाणण विगयतमा विहु अरया। अजि उत्तम ते अगुणे हिं महामुनि अमिय बला विउलकुला प्रणमामि ते भव भयमूरण। जगशरणा मम शरणं चित्तलेहा। देवदाण विन्द चन्द सूरवन्द हट्ठ तुट्ठ जिट्ठ परम लट्ठरुवदन्तरुप्पट्टसे अशुद्ध निद्ध धवल। दन्तपन्ति सन्ति सत्ति कित्ति मुत्ति जुत्ति गुत्ति पवर दित्तते अवन्दधेय सव्वलो अभावि अप्पभावणेय पैसमे समाहिं नाराय ओ। विमल ससीकलाई रे सोमं वितिमिरसूर कराई रे तेयं तिय सव गणाई रे रूवं धरणी दरपवराई रे सारं कुसुमलया सत्ते असया अजियं सारी रे अबले अजियं तव संजमे अजियं एसथुणामि जिणम् अजियं भुवग परिरिङ्गि अम्। सोमगुणे हिं पाव इनतं नवसरयससि ते अगुणे हिं पाव इनतं नवसरयरवि ध्रुवगुणे हिं पाव इनतं तियस गणवई सारगुणे हिं पाव इनतं धरणी धरवई खिज्जि अयम्। तित्तवरप्पवत्तयं तमरयरहि अं धीरजणत्थु अच्छि अं चुअकलिकलुसं सन्ति सुहप्पवत्तयं तिगरणपय ओ सन्ति महं महामुनिं शरणमुवण मे ललि अयम्। विण ओणय सिररइ अञ्जलि ऋषिगण सन्थु अं थिमियं विबुहाहि वदणव इ नरव इ थुअमहि अच्छि अं बहुसो ऐरुग्गय सरय दिवायर समहिय सप्पभं तवसा गयणं गणवियरण समुई चारणवन्दी अं शिरसा किसलयमाला। असुर गरुल परिवन्दियं किन्नरोरगनमं सीयं देवकोडिसय सन्थुवं समणसङ्ग परिवन्दियं सुमुहम्। अभयम् अणहम् अरयम् अरुयम् अजियम् अजियम् पयोपणमे विज्जुविलसियम्। आगयावर विमान दिव्य कणग रहतुरय पहकर स एं हुलियं ससं भमो अरण खुबिय लुलिय चल कुण्डलं गय तिरिड सोहंत मौली माला वेढ ओ। जंसुर संघा सासुर संघा वेरवि उत्ता भक्ति सुजुता आयर भूसिय संभम पिण्डिय सुठु सुविंहिय सवबलोघा। उत्तम कञ्चन रयण परुविय भासुरभूषण भासुरि अङ्गा गाय समोणय भक्ति वसागय पञ्जलिपेसिय सीसपणामा रयणमाला। वन्दि ऊणथो ऊणतोजिनं तिगुणमेवय पुणोपयाहिनं पणमि ऊणय जिणं सुरासुरा पमुयि आसभवणाइं तो गया खित्तयं तं महामुनि महं पिपञ्जलि रागदोषभय मोहवज्जियं देवदानव नरिन्दवन्दियं सन्तिमुत्तमं महातवं नमे खित्तयम्। अम्बरन्तरवि आरणि आहिं ललिय हंस बहुगामिनि आहिं पीन सोणिथणशालिनि आहिं सकल कमलदललो अणि आहिं दिवयम्। पीण निरंतर थणभर विनमिय गाय लयाहिं मणि कंचन पसिडिल मेहल सोहिय सोणी तडाहिं वर खिंखिणी नेउर सतिलय वलय विभूषणी आहिं रई कर चौर मनोहर सुंदर दंसणी आहिं चित्तखरा। देवसुन्दरी हिं पाय वन्दि आहिं वन्दि आय जस्सते सुविक्कमाकमा। अप्पणो निडाल एहिं मण्डनोड्डणप्पगार एहिं केहिं केहिं वि अवङ्गति लय। पत्तलेह नाम एहिं चिल्ल एहिं संगयङ्गयाहिं बत्ति सन्निविट्ठ वन्दनागयाहिं हुन्ति ते बन्दिया पुणो पुणो नाराय ओ। तमहं जिनचन्दम् अजियं जियमोहं धुव सव्वकिलेसं पय ओ पणमामि नन्दी अयं धुववन्दी अयसा ऋषिगण देवगणेहिं तो देव वहुहिं पय ओ पणमि असा। जस जगुत्तम सासण असा भक्तिवसागय पिण्डी अयाहिं देववरच्छर सा बहु आहिं सुरवरर गुण पण्डी अयाहिं भासुरयं वंश सद्द तन्ति ताल मेली ए ति उक्खराभिराम सद्द मीस एक ए अ सुई समाणनेय शुद्ध सज्ज गीय पाय जाल घंटी आहिं वलय मे हला कलावने उराभिराम सद्द मीस एक ए अ देवनट्टि आहिं हाव भाव विभ्वमप्पगार एहिं नच्चि ऊण अंगहार एहिं वन्दी आय जस्सते सुविक्कमा कमा तयं तिलोय सव्व सत्त सन्ति कारयं पसन्त सव्व पावदोष मे सहं नमामि सन्ति मुत्तमं जिनं नाराय ओ। छत चामर पडागजु जव मंडी आ जयवर मगर तुरय सिरिवच्छ सुलञ्छणा दिवसमुद मंदर दिसागय सोहिया सथियवसह सिंहरह चक वरंकिया ललि अयं सहावलट्ठा समप्प इट्ठा अदोष दुट्ठा गुणे हिं जिट्ठा पसाय सिट्ठा तवेण पुट्ठा सिरिहिं इट्ठा ऋषिहिं जुट्ठा वाणवासी आ ते तवेन दु असव पावया सव्वलो अहि अमूल पावया सन्तु आ अजी असन्ति पायया हुन्तु मे शिव सुहाणदायया अपरान्तिका एवं तव बलविउलं थुवं मये अजिय सन्ति जिनजुवलं ववगय कम्म रयमलं गयिं गयं सासयं विउलं गाहा तं बहु गुणप्पसायं मुख सुहेण परमेण अविसायं नासे उ मे विसायं कुणौ अपरिसावि अप्पसायं गाहा तम्मो ए उव नन्दिं पावे उ अनन्दिसेणमभिनन्दिं परिसा वियसुह नन्दिं ममय दिशौ संजमे नन्दिं गाहा। पक्कीय चौमासीय संवत्सरीय अवस्सबणि अव्वो सो अव्वो सव्वेहिं उवसग्ग निवारणो एसो जो पडई जो अनिसुणई उभो कालंपि अजिय सन्ति थयं नहु हुन्ति तस्स रोगा पुव्वुत्पन्ना विनाशन्ति जयि इच्छः परमपयम् अहवाकित्तिं सुवित्थडं भुवणे ताते लुक्कुद्धरणे जिनवयणे आयरं कुणः।